ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಈ ವರ್ಷದ ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಸೋಮವಾರವಿದು ಕಾರಣ ಏನೆಂದರೆ ಇವತ್ತು ಕಾರ್ತಿಕ ಮಾಸದ ಕೊನೆಯ ಸೋಮವಾರ ಹಾಗೂ ಇಂದು ಸೋಮವಾರದ ದಿನ ಪ್ರದೋಷವು ಬಂದಿದೆ ಈ ದಿನದಂದು ಆಯುಷ್ಮಾನ್ ಯೋಗ ಕೂಡ ಬಂದಿದೆ ಈ ದಿನ ನಾವು ಶ್ರೀ ಈಶ್ವರ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಈಶಾನ ಸ್ತುತಿ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಮನದಾಸೆಗಳೆಲ್ಲ ತುಂಬಾ ಬೇಗ ಈಡೇರುತ್ತವೆ ಹಣಕಾಸಿನ ಸಮಸ್ಯೆಗಳು ದೂರವಾಗುತ್ತವೆ ಮತ್ತು ಪಾಪಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ ಕಾರಣಾಂತರಗಳಿಂದ ಮಂತ್ರ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಮಂತ್ರವನ್ನು ಶ್ರವಣ ಮಾಡಿ ಬಂಧುಗಳೇ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಗ್ಯಾಸ್ಟ್ರಿಕ್ ಸಮಸ್ಯೆಯಿಂದ ತಲೆನೋವು ಬಂದಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಅರ್ಧ ಲೋಟ ಬಿಸಿ ನೀರಿಗೆ ಒಂದು ಸಣ್ಣ ತುಂಡು ಹಿಂಗನ್ನು ಹಾಕಿ ನಂತರ ಈ ಹಿಂಗನ್ನು ನೀರಿನಲ್ಲಿ ಕರಗಿಸಿ ಈ ನೀರನ್ನು ಆಮೇಲೆ ಕುಡಿಯಿರಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಸ್ವಲ್ಪ ಸಮಯದ ನಂತರ ತಲೆನೋವು ಕಡಿಮೆಯಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ मंत्र श्रवण 마ಡುವಾಗ ಓಂ ನಮಃ ಶಿವಾಯ ಎಂದು ಕಾಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಮಹಾದೇವಂ ಹರಂ ಸಾಣುಂ ವರদম ಭುವನೇಶ್ವರಂ ಜಗತ್ಪ್ರಧಾನಮಧikam ಜಗತ್ರೀತಮಧೀಶರಂ ಮಹಾದೇವಂ ಹರಂ ಸಾಣುಂ वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदम् भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदम् भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं भुवनेश्वरम् जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदम् भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदम् भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदम् भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवम् हरं स्थाणुम् वरदम् भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदम् भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् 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 जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदम् भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदम् भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् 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 जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं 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 भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् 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 जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् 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 जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदं भुवनेश्वरं जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुम् वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं वरदं भुवनेश्वरम् जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम् महादेवं हरं स्थाणुं भुवनेश्वरं। जगत्प्रधानमधिकम् जगत्प्रीतमधीश्वरम्